नारायण की महिमा है अपरंपार। 7 घोड़ों के रथ पर सवार भगवान सूर्य आए आपके द्वार। किरणों से भरे आपका घर संसार, सदा सुखी रहें आप और आपका परिवार। सूर्य देवाय नमो नमः। आप सभी प्यारे भक्तों को जय श्री सीताराम, जय श्री राधे श्याम। प्यारे भक्तों, सूर्य देव जी प्रत्यक्ष देवता हैं जो प्रत्यक्ष रूप से अपने भक्तों को दर्शन देते हैं, अपनी चमक से सारे संसार को चमकाते हैं। हमने अब तक सूर्य नारायण जी के अनेकों मंत्र करे, प्रार्थना मंत्र करा, वैदिक मंत्र करा, गायत्री मंत्र करा, आरोग्य लाभ मंत्र करा, धन लाभ मंत्र करा, बहुत सारे मंत्र करे। आज हम आप जी को जो मंत्र बताने वाले हैं वो सूर्य नारायण जी की महिमा का गान करेगा। ये इतना प्यारा मंत्र है, यदि आप इस मंत्र का जाप सच्चे मन से प्रेम से कर लेते हैं तो आपका भाग्य उज्जवल होना तय है। इस मंत्र का अर्थ है, सबके प्रेरक सूर्य देव स्वर्णिम रथ में विराजमान होकर अंधकार पूर्ण अंतरिक्ष पथ में विचरण करते हुए देवों और मानवों को उनके कार्यों में लगाते हुए लोगों को देखते हुए आगे चल रहे हैं। इस मंत्र का भाव ये है कि भाग्य के विधाता हमारे जीवन का भी मार्गदर्शन करें। तो आइए भक्तों, हमारे भाग्य के विधाता सूर्य भगवान जी का महिमा मंत्र जाप शुरू करते हैं। मंत्र जाप का फल लेने के लिए आखिर तक हमारे साथ मंत्र उच्चारण अथवा श्रवण करें। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्। ओम आकृष्णेन रजसा वर्तमानो निवेशयन् मरितम मर्तयञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्।
ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्
ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ
आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्। ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्।
ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन्
ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यतिभुवनानि पश्यन्
ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितममर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्
ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो यति भुवनानि पश्यन्
ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन् ॐ आकृशनेन रजसा वर्तमानो निवेशयन् मरितं मर्त्यञ्च हिरण्येन सविता रथेन देवो व्यतिभुवनानि पश्यन्